कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते एकादश स्कन्धे अथ द्वाविंशोऽध्यायः। उद्धव उवाच कथितत्वानि विश्वेश सङ्ख्यात्यान् ऋषभी प्रभो नवैकादश पञ्चस्त्रियाथ्यत्वमिह शुश्रुम। केचित् षड्विंशतिप्राहुर् अपरे पञ्चविंशतिं सप्तेके नवषट् केचित् चत्वार्येकादशापरे केचित् सप्तदश प्राहुः षोडशैके त्रयोदश एतावत्त्वं हि सङ्ख्यानां ऋषयो यद्विवक्षया गायन्ति पृथगायुष्मन् यदं नो वक्तुमर्हसि। श्रीभगवानुवाच युक्तं च सन्ति सर्वत्र भाषन्ते ब्राह्मणा यथा मायां मदीयामुद्ग्रह्य वदतां किं नु दुर्घटं नैतदेवं यथार्थत्वं यदहं वच्मि तत्तथा एवं विवदतां हेतुं शक्तयो मे दुरत्ययाः यासां व्यतिकरादासीद् विकल्पो वदतां पदं प्राप्ते शमदमेप्येति वादस्तमनुशाम्यति परस्परानुप्रवेशात् तत्त्वानां पुरुषर्षभ पौर्वापर्यप्रसङ्ख्यानं यथा वक्तुर्विवक्षितम् एकस्मिन्नपि दृश्यन्ते प्रविष्टानीतराणि च पूर्वस्मिन् वा परस्मिन् वा तत्ते तत्त्वानि सर्वशः पौर्वापर्यमतोमीशां प्रसङ्ख्यानम् अभीप्स्यतां यथा विवक्तं यद्वक्त्रं गृणीमो युक्तिसम्भवात् अनाद्यविद्यायुक्तस्य पुरुषस्यात्मवेदनं स्वतो न सम्भवादन्यस्तत्त्वज्ञो ज्ञानदो भवेत् पुरुषेश्वरयोरत्र नो वैलक्षण्यमण्वपि तदन्यकल्पनापार्था ज्ञानं च प्रकृतिर्गुणः प्रकृतिर्गुणसाम्यं वै प्रकृतिर्नात्मनो गुणाः सत्त्वं रजस्तम इति सित्युत्पत्त्यन्तहेतवः सत्त्वं ज्ञानं रजः कर्म तमो ज्ञानमिहोच्यते गुणो व्यतिकरः कालः स्वभावसूत्रमेव च पुरुष प्रकृतिर्व्यक्तम् अहङ्कारो नभो नीलः ज्योतिरापक्षितिरिति तत्त्वान्युक्तानि मे नव श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयः वाक्पाण्योपस्थपावङ्घ्रि कर्माण्यङ्गोभयं मनः शब्दस्पर्शो रसो गन्धो रूपं चेत्यर्थजातयः गत्युत्युक्सर्गशिल्पानि कर्मायतनसिद्धयः सर्गादौ प्रकृतिर्यस्य कार्यकारणरूपिणी सत्त्वादिभिर्गुणैर्धत्ते पुरुषो व्यक्त ईक्षते व्यक्तादयो विकुर्वाणा धातव पुरुषेक्षया लब्धवीर्या सजन्त्यण्डं संहता प्रकृतिर्बलात् सप्तैव धातव इति तत्रार्था पञ्चखादयः ज्ञानमात्मोभयाधारस्ततो देहेन्द्रियाशवः षडित्यत्रापि भूतानि पञ्चषष्टपरोपमान् तैर्युक्त आत्मसम्भूतैः षष्ट्वेदं समुपाविशत् चत्वार्येवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जातं जन्मावयविनः खलु सङ्ख्याने सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चैकमनसा आत्मा सप्तदश स्मृतः तद्वत्षोडशसङ्ख्याने आत्मैव मन उच्यते भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश एकादशत्व आत्मासौ महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषस्य न वेत्यथ इति नानाप्रसङ्ख्यानं तत्त्वानां ऋषभीकृतं सर्वं न्यायं युक्तिमत्वात् विदुषां किमशोभनम्। उद्धव उवाच प्रकृतिपुरुषस्योभौ यदप्यात्मविलक्षणौ अन्योन्याप्राश्रयात् कृष्ण दृश्यते न भेदा तयोः प्रकृतौ लक्ष्यते आत्मा प्रकृतिश्च तथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि
छेत्तुमर्हसि सर्वज्ञ वचोभिर्नयनैपुणैः तत्त्वतो ज्ञानं हि जीवानां प्रमोषस्तेऽत्र शक्तितः त्वमेव यात्ममायाया गतिं वेत्थ न चापरः। श्रीभगवानुवाच प्रकृतिपुरुषश्चेति विकल्पपुरुषर्षभ एष वैकारिकसर्गो गुणव्यतिकरात्मकः ममाङ्गमाया गुणमयी अनेकधा विकल्पबुद्धिश्च गुणे विधत्ते वैकारिकस्त्रीविदोऽध्यात्ममेकम् अथाधिदैवम् अधिभूतमन्यत् दृग्रूपमार्कं वपुरत्र रन्ध्रे परस्परं सिद्ध्यति यस्वतखे आत्मा यदेषाम् अपरो य आद्यः स्वयानुभूत्याखिलसिद्धसिद्धिः एवं त्वगादिश्रवणादिचक्षुर्जिह्वादिनाशादि च चेत्तयुक्तं योऽसौ गुणक्षो वक्रतो विकार प्रधानमूलान् महतः प्रसूतः अहं त्रिवन्मोहविकल्पहेतुर्वैकारिकस्तामस इन्द्रियश्च आत्मा परिज्ञानमयो विवादो यस्तीति नास्तीति विदार्थनिष्ठः व्यर्थोऽपि नैवोपरमेत पुंसां मत्तपरावृत्तधियां स्वलोकात्। उद्धव उवाच त्वत्तपरावृतधिय स्वकृतैः कर्मभिः प्रभो उच्चावचा यथा देहान् गृह्णन्ति विसृजन्ति च तन्ममाख्याहि गोविन्द दुर्विभाव्यमनात्मभिः न ये तत्प्रायशो लोके विद्वांसः सन्ति वञ्चिताः। श्रीभगवानुवाच मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकाल्लोकं प्रयात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोनुविषयान् दृष्टान्वानुश्रुतानथ उद्यसीदत्कर्मतन्त्रं स्मृतिस्तदनुशाम्यति विषयाभिनिवेशेन नात्मानं यस्मरेत् पुनः जन्तोर्वैकश्चिद्धेतोर्मृत्युरन्त्यविस्मृतिः जन्मत्वात्मतया पुंसः सर्वभावेन भूरिद विषयस्वीकृतिं प्राहुर्यथा स्वप्नमनोरथः स्वप्नं मनोरथं चेत्थं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमिवात्मानम् अपूर्वं चानुपश्यति इन्द्रियायन सृष्टेदं त्रैविध्यं भाति वस्तुनि बहिरन्तरभिदा हेतुर्जनो सज्जनकृद्यथा नित्यदायङ्गभूतानि भवन्ति न भवन्ति च कालेनालक्ष्यवेगेन सूक्ष्मत्वात् तन्न दृश्यते यथार्चसां स्रोतसां च फलानां वा वनस्पतेः तथैव सर्वभूतानां वयोवस्थादय कृताः सोऽयं दीपोर्चसां यद्वत् स्रोतसां तदिदं जलं सोऽयं पुमानते नृणां मृषागेधिर्मृषायुषां मा स्वस्य कर्मबीजेन जायते सोऽप्ययं पुमान् म्रियते वामरो भ्रान्त्या यथाग्निर्दारुसंयुतः निषेकगर्वजन्मानि बाल्यकौमारयौवनं वयो मध्यं जरामृत्युरित्यवस्थास्तनोर्नव एतामनोरथमयैर्हन्यस्योच्चावचस्तनुः गुणसङ्गात् उपादत्ते क्वचित् कश्चिज्जहाति च आत्मान पितृपुत्राभ्याम् अनुमेयौ भवाप्ययौ न भवाप्ययवस्तूनाम् अविज्ञोद्वयलक्षणः तयोर्बीजविपाकाभ्यां यो विद्वान् जन्मसंयमौ तरोर्विलक्षणो द्रष्टा एवं द्रष्टा तनो पृथक् प्रकृतेरेवमात्मानम् अविविच्यावुधः पुमान् तत्त्वेन स्पर्शसम्मूढः संसारं प्रतिपद्यते सत्त्वसङ्गादृशीन् देवान् रजसासुरमानुषान् तमसा भूततिर्यक्त्वं भ्रामितो याति कर्मभिः नित्यतो गायत पश्यन् यथैवानुकरोति तान् एवं बुद्धिगुणान् पश्यन् न निहोप्यनुकार्यते यथाम्भसा प्रचलता तरवोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमति बभू यथा मनोरथधियो विषयानुभवो मृषा
स्वप्नदृष्टाश्च दासाः तथा संसार आत्मनः अर्थेय विद्यमानेऽपि संसतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा तस्माद् उद्धवमाभुङ्क्ष विषयान् सदिन्द्रियैः आत्मा ग्रहणनिर्भातं पश्य वैकल्पिकं भ्रमं क्षिप्तोऽवमानितो षद्भिः प्रलब्धो शूयितोऽथवा ताडितः सन्निबद्धो वा वृत्त्या वा परिहापितः निष्ठितो मूत्रितो वाग्यैर्बहुदैवं प्रकम्पितः श्रेयस्कामकृच्छ्रगत आत्मनात्मानमुद्धरेत् उद्धव उवाच यथैवमनुबुध्येयं वदनो वदतां वर सोदुष्यहमिमं मन्ये आत्मन्यषदतिक्रमं विदुषामपि विश्वात्मन् प्रकृतिर्हि वलीयसी ऋते त्वधर्मनिरतान् शान्तास्ते चरणालयान्। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादश स्कन्धे द्वाविंशोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।